ओम नमो भगवते वासुदेवाय अथ षष्ठोऽध्यायः मैत्रेय उवाच अथ देवगणा सर्वे रुद्रानीकैः पराजिताः शूलपट्टिश निस्त्रिंश गदा परिघमुद्गरैः संचिन्न भिन्न सर्वांगा सर्तिक सभ्या भयाकुलाः स्वयंभुवे नमस्कृत्य कास्न्येनैतन्यवेदयन् उपलभ्य पुरैवैतद्भगवानब्जसंभवः नारायणश्च विश्वात्मा न कस्याध्वरमीयतुः तदागर्ण्य विभुप्राह तेजीयसि कृतागसि क्षेमाय तत्र सा भूयान्न प्रायेण बुभूषताम् अथापि यूयम् कृतकिल्बिषाभवम् ये बर्हिषो भागभाजम् परादुः प्रसादयध्वम् परिशुद्धचेतसा क्षिप्रप्रसादम् प्रगृहीताङ्घ्रिपद्मम् आशासाना जीवितमध्वरस्य लोकस्सपालः कुपितेन यस्मिन् तमाशुदेवम् प्रयया विहीनं क्षमापयध्वं हृदि विद्धं दुरुक्तैः नाहं न यज्ञो न च यूयमन्ये ये देहभाजो मुनयश्च तत्त्वं विदुः प्रमाणं बलवीर्योर्वा यस्यात्मतन्त्रस्य क उपायं विधित्सेत् स इत्थमादिश्य सुरानजस्तैः समन्वितः पितृभिः सप्रजेशैः ययौ सोधिष्ण्यान्निलयं पुरद्विषः कैलासमद्रिप्रवरं प्रियं प्रभोः जन्मौषधितपोमन्त्रयोगसिद्धैर्नरेतरैः जुष्टं किन्नरगन्धर्वैः अप्सरोभिर्वृतं सदा नानामणिमयैः शृङ्गैः नानाधातुविचित्रितैः नानाद्रुमलतागुल्मैः नानामृगगणावृतैः नानामलप्रस्रवणैः नानाकन्दरसानुभिः रमणं विहरन्तीनां रमणैः सिद्धयोषिताम् मयूरकेकाभिरुतं मदान्धाळिविमूर्च्छितं प्लावितैरक्तकण्ठानां कूजितैश्च पदतृणाम् आह्वयन्तमिवोद्धस्तैर्द्विजान् कामदुघैर्द्रुमैः व्रजन्तमिव मादङ्गैः गृणन्तमिव निर्झरैः मन्दारैः पारिजातैश्च सरलैश्चोपशोभितं तमालैः सालतालैश्च कोविदारासनार्जुनैः चूतैः कदम्बैर्नीपैश्च नागपुन्नागचम्पकैः पाटलाशोकबकुलैः कुन्दैः कुरवकैरपि स्वर्णार्णशतपत्रैश्च वररेणुकजादिभिः कुब्जगैर्मल्लिकाभिश्च माधवीभिश्च मण्डितं पनसोदुम्बराश्वत्थप्लक्षन्यग्रोधहिङ्गुभिः भूर्जैः ओषधिभिः पूगैराजपूगैश्च जम्बुभिः खर्जूराम्रातकाम्राद्यैः प्रियाळमधुकेङ्गुदैः द्रुमजातिभिरन्यैश्च राजितं वेणुकीचकैः कुमुदोत्पलकलहारशतपत्रवनर्धिभिः नळिनीशुकळं कूजदघगवृन्दोपशोभितं मृगैश्शाखामृगैः क्रोडैः मृगेन्द्रैः ऋक्षशल्यकैः गवयैशरभैः व्याघ्रैरुरुभिर्महिषादिभिः कर्णान्त्रैकपदाश्वास्यैः निर्जुष्टं व्रकनाभिभिः कदळीषण्डसमृद्धनळिनीपुलिनश्रियं पद्यस्तं नन्दया सत्याः स्नानपुण्यतरोदया विलोक्य भूतेशगिरिं विबुधा विस्मयं ययुः ददृशुस्तत्र ते रम्यामळकां नाम वैपुरीं वनं सौगन्धिकं चापि यत्र तन्नाम पङ्कजं नन्दाचाळकनन्दा सरितौ बाह्यतः पुरः तीर्थपादपदाम्भोजरजसातीव पावने ययोऽसुरस्त्रियः क्षत्तरवरुह्य सुधिष्ण्यतः क्रीडन्ति पुंसस्सिञ्जन्त्यो विगाह्य रतिकर्षिताः ययोस्तत् स्नानविभ्रष्टनवकुङ्कुमपिञ्जरं वितृषोऽपि पिबन्त्यम्भः पाययन्तो गजा गजीः तारहेममहारत्नविमानशतसङ्कुलां जुष्टां पुण्यजनस्त्रीभिः यथाखं सतदिद्घनं हित्वा यक्षेश्वरपुरीं वनं सौगन्धिकं च तत् द्रुमैः कामदुघैर्हृद्यं चित्रमाल्यफलच्छदैः
रक्तकंठ खगानीक स्वरमंडित षट्पदं कलहंसकुल प्रेष्ठं खरदंड जलाशयं वनकुंजर संघृष्ट हरिचंदन वायुना अधिपुण्यजन स्त्रीणां मुहुरुन्मथ यन्मनः वैडूर्यकृत सोपानावाप्य उत्पलमालिनीः प्राप्तं किं पुरुषैर्दृष्ट्वा त आराददृशुर्वटं सयोजन शतोत्सेधः पादोन विटपायतः पज्यकृताचलच्छायो निर्नीडस्तापवर्जितः तस्मिन् महायोगमये मुमुक्षुशरणे सुराः ददृशुशिवमासीनम् त्यक्तामर्षमिवान्तकम् सनन्दनाद्यैः महासिद्धैः शान्तैः संशान्तविग्रहम् उपास्यमानं सख्या च भर्त्रा गुह्यकरक्षसाम् विद्या तपोयोगपथमास्थितं तमधीश्वरं चरन्तं विश्वसुहृदं वात्सल्याल्लोकमङ्गलं लिङ्गं च तापसाभीष्टं भस्मदण्डजटाजिनम् अङ्गेन सन्ध्याभ्ररुचा चंद्रलेखां च बिभ्रतम् उपविष्टं दर्भमय्यां ब्रस्यां ब्रह्मसनातनं नारदाय प्रवोचन्तं पृच्छते शृण्वतां सतां कृत्वोरौ दक्षिणे सव्यं पादपद्मं च जानुनि बाहुं प्रकोष्ठे अक्षमालां आसीनं तर्कमुद्रया तं ब्रह्मनिर्वाणसमाधिमाश्रितं व्युपाश्रितं गिरिशं योगकक्षां सलोकपालामुनयो मनूनां आद्यं मनुं प्राञ्जलयः प्रणेमुः सतूपलभ्यागतमात्मयोनिं सुरासुरेशैः अभिवन्दिताङ्घ्रिः उत्थाय चक्रे शिरसाभिवन्दनम् अर्हत्तमः कस्य यथैव विष्णुः तथा परे सिद्धगणामहर्षिभिः ये वै समन्तादनु नीललोहितं नमस्कृतः प्राह शशाङ्कशेखरं कृतप्रणामं प्रहसन्निवात्मभूः ब्रह्मोवाच जाने त्वामीशं विश्वस्य जगतो योनिबीजयोः शक्ते शिवस्य च परं यत्तद्ब्रह्म निरन्तरम् त्वमेव भगवन्नेतच्छिवशक्त्योः सरूपयोः विश्वं सृजसि पास्यत्सि क्रीडन्नूर्णपटो यथा त्वमेव धर्मार्थदुःखाभिपत्तये दक्षेण सूत्रेण ससर्जिथाध्वरं त्वयैव लोके अवसिताश्च सेतवो यान्ब्राह्मणाः श्रद्दधते धृतव्रताः त्वं कर्मणां मङ्गलमङ्गलानां कर्तुः स्म लोकं तनुषे स्वः परं वा अमङ्गलानां च तमिश्रमुल्बणं विपद्ययः केन तदेव कस्यचित् न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेषु अभिपश्यतां तव भूतानि चात्मन्यपृथक् निदृक्षताम् प्रायेण रोषोऽभिभवेत् यथा पशुं पृथग्धियः कर्मदृशो दुराशयाः परोदयेनार्पितहृद्रुजोनिशं पराण्दुरुक्तैः विदुदन्ति अरुन्तुदाः तान्मावधीद्दैववधान् भवद्विधः यस्मिन् यदा पुष्करनाभमायया दुरन्तया स्पृष्टधियः पृथग्दृशः कुर्वन्ति तत्र ह्यनुकम्पया कृपां न साधवो दैवबलात् कृते क्रमं भवांस्तु पुंसः परमस्य मायया दुरन्तया स्पृष्टमतिः समस्तदृग् तया हतात्मस्वनुकर्म चेतस्सु अनुग्रहं कर्तुमिहार्हसि प्रभो कुर्वध्वरस्योद्धरणं हतस्य भोः त्वया समाप्तस्य मनो प्रजापतेः न यत्र भागं तव भागिनो दुदुः कुयज्विनो येन मखो निनीयते जीवताद्यजमानोऽयं प्रपद्येदाक्षिणी भगः भृगोः श्मश्रूणिरोहन्तु पूष्णोदन्ताश्च पूर्ववत् देवानां भग्नगात्राणां मृत्विजां चायुधाश्मभिः भवतानुगृहीतानां आशुमन्योस्त्वनातुरम् एष ते रुद्रभागोऽस्तु यदुच्छिष्टोऽध्वरस्य वै यज्ञस्ते रुद्रभागेन
കൽപതാമദ്യ യജ്ഞഹൻ ശ്രീഹരയേ നമ ഇതി ശ്രീമദ്ഭാഗവതേ മഹാപുരാണേ ചതുർത്ഥസ്കന്ധേ രുദ്രസാന്ത്വനം നാമ ഷഷ്ഠോധ്യായഃ സർവത്ര ഗോവിന്ദനാമസങ്കീർത്തനം ഗോവിന്ദ ഗോവിന്ദ